गुरुर्ब्रह्मा गुरुर्विष्णुः गुरुर्देवो महेश्वरः गुरुः साक्षात् परं ब्रह्म तस्मै श्रीगुरवे नमः। ओम। अत्र पूर्वपक्षी कः इति स्पष्टं न ज्ञायते। आक्षेपकः द्विषष्टितमे आक्षेपस्य प्रमाणविरुद्धम् एकात्मज्ञानम् इति आक्षेपः। ఈ పూర్వముక్తం సృష్టి ప్రక్రియ ప్రవేశస్థ అర్థవాదः సృష్టి ప్రక్రియ మాత్రం ప్రవేశస్థు కథామాత్రం తాత్పర్యం తు ఏకాత్మ ప్రతిపత్తిః ఇతి సిద్ధాంతినా ఉక్తం। ఏతత్ శ్రుత్వా పూర్వపక్షి ఆక్షిపతి కథం ఏకాత్మా భవతి, ఆత్మనః ఏకత్వం కేనచిదపి ప్రమాణేన న సిద్ధ్యతి, ప్రమాణేన తు ఆత్మనః త్రైవిధ్యం సిద్ధ్యతి ఇతి పూర్వపక్షిణः ఆక్షేపः। ఆత్మనః త్రైవిధ్య ఆత్మ ఇతి ఆత్మనః త్రివిధత్వం కస్య పక్షः ఇతి న శక్యతే జ్ఞాతుం। శ్రీచరణైరపి కస్య ఇయం పక్షः ఇతి నోక్తः। నైయాయికానాం మతే ఆత్మ ద్వివిధः एव, ఈశ్వరः జీవः। అత్ర ఉచ్యతే ఈశ్వరాత్ విలక్షణः పరమాత్మ इति। ఈశ్వరాత్ విలక్షణः పరమాత్మ इति ఈశ్వరాత్ విలక్షణः न केनचित् उच्यते। स अद्वैती एव भवेत्, अद्वैती एव भवेत्। अद्वैती अस्ति चेत् कथं युज्यते? द्वैताद्वैती भवेदिति मम कल्पना। यद्यपि श्रीचरणैर्नोक्तं न किञ्चिदुक्तम् अत्र। कस्यैयम् आक्षेपः इति कुत्रचिदुक्तं किम्? आक्षेपः एकात्मप्रमाणविरुद्धं पश्यामि। कस्य इयं पक्षः इति पूर्वपक्षिणः आक्षेपः इति द्वितीयटिप्पणं संस्कृते पठामि। जगतः सृष्टेषु शरीरेषु आत्मनः प्रवेशः ततो ब्रह्मणः साक्षात्कारः इत्येतत् कथनम् आत्मैक्यज्ञानाय इति सिद्धान्तिकथनमुद्दिश्य सृष्टिप्रवेशः एतत् सर्वम् आत्मनः एकत्वप्रतिपादनायैव इति सिद्धान्तिवचनमभिलक्ष्य पूर्वपक्षीभूते आत्मज्ञानं प्रत्यक्षम् अनुमानम् इति प्रमाणत्रयेण विरुध्यते इति आक्षेपमुत्थापितवान्। इष्टे आक्षेपं करोति पूर्वपक्षी इत्युच्यते। पूर्वपक्षी कः इति स्पष्टं नोच्यते। द्वैताद्वैती भवेदिति मम कल्पना। ते व्यावहारिकदृष्ट्या ईश्वरम् अङ्गीकुर्वन्ति, पारमार्थिकदृष्ट्या परमात्मानं। किन्तु तत्र ते द्वैताद्वैतिनः परमार्थे आत्मनः ऐक्यम् अङ्गीकुर्वन्ति। अयं तु आत्मनः ऐक्यं न अङ्गीकरोति, त्रिविध आत्मानः पृथक् तिष्ठन्ति इति मन्यते। अयं न कस्यचित् आक्षेपः, तादृशपूर्वपक्षी नास्त्येव। शङ्कराचार्यकालेपि नासीत्, तादृशपूर्वपक्षी कुत्रचिदपि नास्ति। अत एव श्रीचरणैः न किञ्चिदुक्तं। कस्य आक्षेपः, कोऽयं पूर्वपक्षी इति श्रीचरणैर्नोक्तः अल्लवे। अस्तु नाम अग्रे गच्छामः। वयं तु अत्र पश्य, जीवः एकः, तत्तत् द्विषष्टितमं पुनः पठामि। तत्र किञ्चित् वक्तव्यमस्ति। आक्षेपः द्विषष्टितमं। ननु त्रयः आत्मानः
त्रयस्सन्ति इति आक्षेपकः। प्रथमः भोक्ता कर्ता संसारः जीवः एकः ಅಂದರೆ कर्ता भोक्ता संसारी संसारी जीवः जीवात्मा एकः सर्व लोकशास्त्रप्रसिद्धः लोकप्रसिद्धः शास्त्रप्रसिद्धश्च लोके अपि जीवाः मन्यन्ते जीवात्मा अस्ति इति शास्त्रे अपि प्रसिद्धो अस्ति एवं जीवात्मा सर्वलोकप्रसिद्धः सी लोकशास्त्रप्रसिद्धः इति युज्यते किन्तु अग्रे स वदति पूर्वपक्षी प्रमाणसिद्धः जीवः इति जीवः प्रमाणसिद्धो न भवति लोकसिद्धः पश्य लोकसिद्ध इत्युक्ते लोके अनुभवे सर्वेषाम् अनुभवे अहं कर्ता भोक्ता संसारी अस्मि इति सर्वोऽपि मन्यते तेन ज्ञायते लोके प्रसिद्धः अस्ति जीवात्मा किन्तु प्रसिद्धि अध्यासपूर्वकमपि भवेत् प्रसिद्धिः अध्यासपूर्वकोऽपि भवेत् तावन्मात्रेण जीवस्य वास्तविकत्वम् इत्युक्ते प्रमाणसिद्धं न आयाति प्रमाणसिद्धत्वं नायाति अत एव अत्र सम्यगुक्तं लोकशास्त्रप्रसिद्धः अत्र प्रमाणं नानयति प्रत्यक्षप्रमाणेन सिद्धं वा अनुमानेन सिद्धं वा केन प्रमाणेन सिद्धमिति प्रमाणसिद्धिं नानयति प्रसिद्धिं वदति लोके प्रसिद्धः तथा शास्त्रे च प्रसिद्धः इक द्वितीयं च पश्य द्वितीयं कथं प्रसिद्धः ईश्वरः अनेक प्राणिकर्मफलोपभोग योग्य अनेक अधिष्ठानवल्लोकदेहनिर्माणेन लिङ्गेन यथाशास्त्रप्रदर्शितेन पुरप्रासादादिनिर्माणलिङ्गेन तद्विषयकौशलज्ञानवान् तत्कर्ता तक्षादिरिव ईश्वरः सर्वज्ञो जगतः कर्ता द्वितीयः चेतनात्मा अवगम्यते इति अब्बा अतिदीर्घवाक्यं भगवत्पादानाम् अतिदीर्घवाक्यम् एतत् ईश्वरप्रतिपादकं वाक्यम् अनेक एतत् विस्तरेण विचारितं किं न विचारितः ओ ह्यस्तनपाठे किमुक्तः एतदेव ಅಂದರೆ ಅತೀತ ಭಾಷ್ಯಭಾಗः ओ तत्रापि किमपि त्यक्तं किं पठितव्यं किं ಓದದೆ ಬಿಟ್ಟಿದ್ದೇನಾದರೂ ಇದೆಯಾ 60 ಓ ಇನ್ನು ಓದಲಿಲ್ಲವಾ ನಾನು ಯಾವುದು ಓದಿದ್ದೀವೋ ನೆನಪೇ ಆಗ್ತಾ ಇಲ್ಲ ನೀವು ಯಾವ ಭಾಷೆ ಭಾಗ ಹೇಳು 60th ಓದಿದ್ದೀವ ಓ ಆಗ ಪ್ರವೇಶಶ್ರುತೇ ಅರ್ಥವಾದತ್ತು ಅಯ್ಯೋ ನಿನ್ನ ಹೇಳಿಬಿಟ್ಟೆ ನಾನು ಅಯ್ಯೋ ನಾನು ಅದು ಆಯಿತು ಅಂದ್ಕೊಂಡು ಮುಂದೆ ಹೋಗಿದ್ದೀನಿ ನಾನದು ಷಷ್ಠತಮಃ ಭಾಷ್ಯಭಾಗः ಅಭೂದಿತಿ ಮತ್ವಾ ತಸ್ಯ ಪೂರ್ವತನ ಪುನರಾವೃತ್ತಿः ಇತಿ ಅತೀತಪಾಠಸ್ಯ ಸಂಕ್ಷೇಪಸಾರः इति अवोचम् अतीतपाठमिति मत्वा अतीतपाठं मत्वा तस्य सारसंक्षेपः ह्यस्तने पाठे उक्तः मया ओ अधुना ज्ञायते हां अधुना अस्तु अस्तु आक्षेपात् 60ನೇದಾಯ್ತಾ ओ ओके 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 आक्षेपः 61तम भाष्यभागं पठामि आक्षेपादारभ्य अस्तु तर्हि सर्वमेवेदम् अनुपपन्नं तत्र विरुद्धमिव भाति किं विरुद्धं विरुद्धं भाति इति पूर्वपक्षेण उक्ते सति सिद्धान्तिनः विरोध अंशान्
अधिकान् आनीय अतिरिक्तान् आनीय प्रदर्शयति सि पुनः परिहारं पठामि षष्टितमं परिहारं ननु अत्यल्पमिदं चोद्यं तव प्रश्नं वैरुध्यं यदस्ति विरोधः अत्यल्पः विरोधः त्वया उक्तः विरोधस्तु अनेकविषयेषु अस्ति न तु द्वित्राविषयेषु विरोधः अनेकविषयेषु परम् अनेकविषयेषु विरोधः अस्ति इति यथा बहु च अत्र चोदयितव्यम् इत्युक्ते आक्षेपितव्यविषयाः बहवः सन्ति यथा अकरणः सन् ईक्षते अत्र विरोधः नास्ति किं चोदयितव्यः इत्युक्ते आक्षेपितव्यः अस्ति ईश्वरः करणरहितः ईक्षते इन्नೊಂದು अनुपादाय किञ्चित् लोकान् असृजत अनुपादाय इत्युक्ते उपादानकारणं विना उपादानं स्वीकारः उपादाय इत्युक्ते स्वीकृत्य अनुपादाय इत्युक्ते अस्वीकृत्य किम् अस्वीकृत्य आत्मनो अन्यत् अस्वीकृत्य आत्मनो अन्यत् अनुपादाय आत्ममात्रमासीत् आत्मनो अन्यत् उपादानकारणेन विना कथं सृजति लोके यः कश्चन कर्ता लोके यः कश्चन कर्ता किमपि उपादानम् आत्मनो अतिरिक्तम् आदायैव सृजति तक्षः दारुकण्डमादाय सृजति कुलालः मृत्तिकामादाय घटं सृजति एवं तन्तुवायः तन्तूनादाय वस्त्रं निर्माति एवं सर्वेपि कर्तारः आत्मनो अतिरिक्तं किमपि उपादानमादायैव सृजन्ति अत्र ईश्वरः आदौ इन्द्रियादिभिर्विना इन्द्रियमनोभिर्विना ईक्षते उपादानं विना सृजति असृजत अद्भ्यः पुरुषं समुद्धृत्य अमूर्छयत् सि अद्भ्यः पुरुषं कथम् उद्धारयति उद्धृत्य कथम् उद्धृत्य अमूर्छयत् तस्य अभिज्ञानात् मुखादि निर्भिन्नं तस्य अभिज्ञानमित्युक्ते तस्य चिन्तनेन मुखादि तत्र निर्माति आदौ पिण्डं निर्माय पिण्डे मुखादि अवयवान् करोति निर्भिन्नम् इत्युक्ते भेदयति इत्युक्ते करोति इति पृथक् करोति इति कथं तस्मात् पिण्डात् विभिन्नमुखादि अवयवान् कथं निर्माति मुखादिभ्यश्च अज्ञादयो लोकपालाः तस्य मुखादि अवयवेभ्यः इन्द्रादयो अज्ञादयो लोकपालाः कथम् उत्पाद्यन्ते तेषां च अशनायापिपासादि संयोजनं ते अशनायापिपासादिरहिताः आसन् ते अशनायापिपासादिभिः संयोजिताः ईश्वरेणैव कथं संयोजिताः तदा तदायतनप्रार्थनं ते च देवाः अस्माकम् आयतनं देहि आयतनमित्युक्ते निवासस्थानार्थं ते प्रार्थयन्ते यत्र स्थित्वा वहम् अन्नम् अश्नीमः इति यत्र स्थित्वा अन्नम् अश्नीमः तदर्थं गवादिप्रदर्शनं गवादिशरीरं दर्शयति गवादिशरीरे स्थित्वा अस्माकम् अन्नं पर्याप्तं न भवति गवादिशरीरे स्थित्वा गवादिशरीरे यद्यपि तिष्ठामः तथापि तत्र स्थित्वापि अस्माकं अशना किमुच्यते नापगच्छति अशनाय इत्युक्ते क्षुधा नापगच्छति पिपासा नापगच्छति अत एव किमपि अन्यदपि स्थानं देहि इति प्रार्थयन्ते तेषां यथा तेन मनुष्यशरीरो दत्तः अत्र नोक्तः त्यक्तं परित्यक्तं लुप्तम् अहं योजयामि अत्र तदर्थं गवादिप्रदर्शनम् इत्युक्तं गवादिप्रदर्शनार्थम् अनन्तरं गवादिप्रदर्शनानन्तरं मनुष्यशरीरं दर्शयति मनुष्यशरीरं
निवासस्थानत्वेन संप्राप्य देवादयः संतृप्ताः भवन्ति मनुष्यशरीरे स्थित्वा पर्याप्तम् अन्नं प्राप्नुयाम पर्याप्तं जलं प्राप्नुयाम तेन वयं सन्तुष्टाः इति वदन्ति। अयम् अंशः अत्र लुप्तः मया संयोजितः। तेषां यथायतनप्रवेशनम् एवं शरीरे दत्ते सति तस्मिन् मनुष्यशरीरे तत्तत् स्थानेषु चक्षुस्थाने एकः देवः, श्रोत्रस्थाने अन्यो देवः, तत्तत् इन्द्रियस्थाने ते प्रविशन्ति। सृष्टस्य इक आदौ स्थानं दत्तं, देवाः सृष्टाः, देवानां स्थानं दत्तं, अनन्तरं च तेषाम् अन्नं सृष्टव्यम्। आदौ अन्नं सृष्टे सति अन्नम् एकपिण्डरूप अन्ने सृष्टे सति तत् पिण्डं पलायते, वागादिभिस्तज्जिगृक्षा जायते, विविध इन्द्रियैः तत् जिगृक्षा ಅಂದರೆ ग्रहीतुमिच्छा जिगृक्षा, वागादि इन्द्रियैः तदन्नं ग्रहीतुमिच्छा जायते, अन्ततो गत्वा ते गृह्णन्ति। इत्येतत् सर्वं सीमाविदारणप्रवेशसममेव। तत्र पूर्वपक्षी आक्षिपति सीमां विदार्य, सीमानं विदार्य, सीमा इत्युक्ते शीर्षोपरि यश्छिद्रः अस्ति, शिरसि यश्छिद्रः अस्ति स सीमा, नो छिद्रः न, सीमानं विदार्य। सीमा इत्युक्ते मध्यभागः, शिरसः कपालस्य मध्यभागः सीमा उच्यते। सीमानं विदार्य इत्युक्ते कपालं मध्यभागं विदीर्य, मध्यभागं विदार्य, विदार्य इत्युक्ते छिद्रं कृत्वा ततः जीवः प्रविशति इति। तथा न प्रविशति, प्रविशेदित्यपि तदपि न जाने। सीमां विदार्य तत्र प्रविशति। यत्र सीमां विदार्य प्रवेशः न युज्यते इति पूर्वपक्षेण उक्तम्। अत्र सिद्धान्तिभूते न केवलं प्रवेशः न युज्यते, अयुक्तविषयाः बहवः सन्ति, अयुक्तविषयाः बहवः सन्ति इति सिद्धान्तिना उच्यते। अतएव एकः एव प्रवेश एव न आक्षेप्तव्यः, प्रवेश एव न आक्षेपितव्यः, आक्षेपयोग्याः विषयाः बहवः सन्ति। तान् सर्वान् आक्षेपयोग्यान् विषयान् समीकृत्य किमपि तत्र समाधानं परिहारः अन्वेष्टव्यः, परिहारः कर्तव्यः इति। अनन्तरं पदानि एकषष्टितमं एकषष्टितमः भाष्यभागः। आक्षेपकः ब्रूते अस्तु तर्हि सर्वमेवेद अनुपपन्नं। पूर्वपक्षी ब्रूते सर्वमिदं यद्यद् भवता उक्तं तत् सर्वमपि अनुपपन्नं भाति। मया तु प्रवेशः एव आक्षिप्तः, भवता तु आक्षेपयोग्याः बहवो विषयाः आनीताः। अस्तु तर्हि अहं भवता आनीतान् विषयानपि संयोज्य सर्वान् विषयान् आहत्य आक्षिपामि, सर्वान् विषयान् संयोज्य आहत्य आक्षिपामि। अस्तु तर्हि सर्वमेवेदम् अनुपपन्नं। शास्त्रे अनुपपत्तिग्रस्ताः बहवो विषयाः सन्ति। अनुपपत्तिः न तु प्रवेशमात्रे अनुपपत्तिर्नास्ति, अनुपपत्तिग्रस्ताः बहवो विषयाः सन्ति, सर्वेषाम् उपपत्तिर्वक्तव्या। अनुपपत्तिः अस्ति, कथम् उपपत्तिः उपपादनीया, तेषां युक्तियुक्तता उपपादनीया। उपपत्तिः इत्युक्ते उपपादनं, उपपत्तिः इत्युक्ते युक्तता, ಹೊಂದಾಣಿಕೆ। ಅನುಪಪನ್ನಂ ಇತ್ಯುಕ್ತೆ ಹೊಂದಲ್ಲ, ಉಪಪತ್ತಿರ್ವಕ್ತವ್ಯ ಇತ್ಯುಕ್ತೆ ಹೊಂದಾಣಿಕೆ ವಕ್ತವ್ಯ ಇತಿ। ಕಥಂ ಯುಜ್ಯತೆ ಇತಿ ತಸ್ಯ ಯುಕ್ತಿಯುಕ್ತತ್ವಂ ವಕ್ತವ್ಯಂ। ಕಥಂ ಯುಜ್ಯತೆ ಇತಿ ವಕ್ತವ್ಯಂ। ಅಸ್ತು ತರ್ಹಿ ಸರ್ವಮೇವೇದಂ ಅನುಪಪನ್ನಂ ಇತಿ ಕಥಂ ಯುಜ್ಯತೆ? ಸಿದ್ಧಾಂತಿ ಸಮಾದತ್ತೆ ನ ಪರಿಹರತಿ ನ। ಅತ್ರ
ఆత్మావబోధమాత్రస్య వివక్షితత్వాత్. ఏకైక ఘటన సృష్టి ప్రక్రియాయాం ఏకైక ఘటనాం గృహీత్వా విచార్యతే చేత్ ఏకైక ఘటనా నయుజ్యతే. కింటు తత్ర అక్షరార్థం న గృహీత్వా సర్వోయం అర్థవాదః ఇత్యదోషః. సర్వోయం అర్థవాదः. అర్థవాద ఇత్యుక్తే అక్షరార్థం పరిత్యజ్య కిమపి లక్ష్యార్థం గ్రాహ్యం కిమపి అధ్యారోప్య ఉపదేష్టుమిచ్చతి. ఏతత్ అర్థవాద. అర్థవాద ఇత్యుక్తే స్తుతిమాత్రం. స్తుతిమాత్రం ఇత్యుక్తే లక్ష్యార్థः గ్రహీతవ్యः అక్షరార్థः న యుజ్యతే. అత్ర ఏకైకం కథం అకరణః సన్ ఈక్షతే. కరణరహితः ఇంద్రియమనోరహితः ఆత్మా కథం పశ్యతి. పశ్యతి ఇత్యుక్తే కథం సంకల్పం కరోతి. తేన సంకల్పం కరోతి ఇత్యుక్తే సంకల్పవద్ చైతన్యమాత్ర ఏవ ఇది చైతన్యమాత్రతా ప్రతిపాదనం. సంకల్పం తత్ర తైత్తరీయోపనిషది ఉక్తం స ఈక్షత ఇత్యధికృత్య విస్తరేణ విచారితః. తత్ర సంకల్పः చైతన్యమాత్రస్యైవ సంకల్పో జాయతే, జడస్య సంకల్పో న భవతి. జడः సంకల్పయితుం న శక్నోతి. సంకల్పనం ఇత్యుక్తే చింతనం. చింతనం జడస్య చైతన్యస్య స్వభావः న జడస్య. అత ఏవ స సంకల్పయతి ఇత్యుక్తే చైతన్యస్వరూపోయం ఇతి తాత్పర్యం. అక్షరార్థः న గ్రాహ్యः కింటు తాత్పర్యార్థే లక్ష్యార్థే గృహీతే సతి కిం పర్యవస్యతి. కిం పర్యవస్యతి ఇత్యుక్తే సహ చైతన్యమాత్రः ఇతి పర్యవస్యతి. అనుపాదాయ కించిత్ కరోతి ఇత్యుక్తే ఉపాదానకారణం అనపేక్షితం, ఆత్మనో అతిరిక్తం ఉపాదానకారణం అనపేక్షితం. ఆత్మైవ ఉపాదానం ఆత్మైవ నిమిత్తంచ. ఆత్మనః సకాశాత్ సృజతి నతు స్వయం నిమిత్తకారణం మాత్రం భూత్వా స్వయం చైతన్యమాత్రత్వాత్ ఆదౌ చైతన్యసిద్ధిః. ఆదౌ చైతన్యసిద్ధిః. ద్వితీయంచ ఆత్మనో అతిరిక్తం ఉపాదానకారణం నాస్తి. యథా తక్షాదివన్ నాస్తి. తక్షాదిషు ఆత్మనో అతిరిక్తం దారుఖండాదికం ఉపాదానమస్తి. అత్ర ఉపాదానం ఆత్మనో అతిరిక్తం మాయాదికం నాస్తి, ప్రకృత్యాదికం నాస్తి. కుతః ప్రకృతిరపి ఆత్మనైవ నామ. చైతన్యం పరమాత్మనః ఏవ ప్రకృతి ఇతి నామాంతరం. లోకదృష్ట్యా జగద్దృష్ట్యా పరమాత్మనః ఏవ ప్రకృతి ఇతి నామాంతరం. ప్రకృతిర్నామ నాస్తి అన్యత్ కించిత్. ప్రకృతిర్నామ నాస్తి అన్యా కించిత్. తదపి పరమాత్మైవ. అత ఏవ అనుపాదాయ కించిత్. అనుపాదాయ కించిత్ ఇత్యుక్తే స్వయమేవ నిమిత్తకారణం ఉపాదానకారణంచ. స్వయమేవ ఉపాదానకారణం స్వయమేవ నిమిత్తకారణం. అత్ర త్వయా కృతః ఆక్షేపः హ్యః పాఠానంతరం ఆక్షేపకృతः రామానుజాదీనాం పక్షేషు ఉపాదానకారణం కథం యుజ్యతే ఇతి. స ఆక్షేపः అత్ర యుజ్యతే. అత్ర సంయోక్తుం శక్యతే. అత్ర యుజ్యతే ఇత్యుక్తే అత్ర ప్రాసంగికో భవతి. అత్ర ప్రసంగాగతః. అస్మిన్ ప్రసంగేన ప్రసంగగతం భవతి. అంటే ప్రసంగేన సంగతం భవతి ఇత్యర్థః. ఇట్ బికమ్స్ రెలవెంట్ టు ప్రసంగ కాంటెక్స్ట్. సంగతం రెలవెంట్. ప్రసంగేన ఆగతం భవతి, సంగతం భవతి. ప్రసంగేన సంగతం భవతి. అనుపాదాయ కించిత్ కథం. అనుపాదాయ ఇది కిమర్థముచ్యతే? ఉపాదానకారణస్య ఆత్మనో అతిరిక్తస్య అభావాత్. ఉపాదానకారణం ఆత్మనో అతిరిక్తం నాస్తి. ಅಂದರೆ యద్యద్ కారణమపేక్ష. అత్ర మూలా విద్యావాదినో ఏవం మన్యంతే ఆత్మని మాయా అస్తి, ప్రకృతి మాయా అస్తి, మాయా అధిష్ఠితం బ్రహ్మ. మాయా అధిష్ఠితం బ్రహ్మ, మాయోపాధికం బ్రహ్మ, మాయా అధిష్ఠితం బ్రహ్మ,
माया ब्रह्मणः अधीना भवति, ब्रह्म स्वतंत्रो भवति, माया तस्य अधीना भवति, एवं मायायुक्त ईश्वरः जगत्कारणम् इति मूलाविद्यावादिनः ब्रुवन्ति। किन्तु अत्र एवम् उक्ते किं भवति, मायाप्यस्ति ब्रह्माप्यस्ति उभयं मिलित्वा जगत्कारणं भवतः इति, जगत्कारणं भवति इति उक्तम् इव भाति। किन्तु तथा उक्ते किं भवति, कारणस्य द्वैविध्यम् आयाति अथवा कारणस्य सावयवत्वम् आयाति। कारणस्य द्विविधत्वं तु मध्वसिद्धान्ते तु माध्वपक्षे तु द्वैतिनां पक्षे तु कारणं द्विविधम्, उपादानकारणं पृथक्, निमित्तकारणं पृथक्। विशिष्टाद्वैतिनां पक्षे तु यद्यपि कारणं पृथक् नास्ति, कारणं निमित्तकारणस्य परमात्मनः अवयवभूतमेव अस्ति, अवयवभूतमेव अस्ति, किन्तु अवयवी भेदः अस्ति। अत्र मूलाविद्यावादिनां पक्षे किञ्चित् विशिष्टाद्वैतिनां पक्ष इव भाति। ते मन्यन्ते माया अस्ति, माया अधिष्ठितं ब्रह्मास्ति, माया उपाधियुक्तं ब्रह्मैव सृजति इति। अत्र उपाधिसमेतः ईश्वरः सृजति इति सोपाधिक ईश्वरः सृष्टिकर्ता इति आयाति। ओ समयः जातः किं न, 2 निमेषाः सन्ति। अत्र मायासमेतं ब्रह्म इत्युक्ते मायोपहितं ब्रह्म सृजति, सोपाधिकं ब्रह्म सृजति इति। अत्र भेदं पश्य। द्वैतिनां पक्षे उपादानकारणं पृथक् अस्ति, यद्यपि ईश्वराधीनः कार्यं कुरुते, कार्यकरणे एव ईश्वराधीनं, सतत्वे स्वतन्त्रं, सतत्वम् एक्सिस्टेन्स्, सतत्वे स्वतन्त्रः, किन्तु कार्यकरणे ईश्वराधीनः द्वैतिनां पक्षे। विशिष्टाद्वैतिनां पक्षे उपादानकारणम् ईश्वरस्य अवयवः, अवयवत्वात् ईश्वराधीनो भवति, किन्तु अवयवे सति ईश्वरमपि नियमयति। नियमयति इत्युक्ते किञ्चित् निगृह्णाति इति, नियमयति इति कंट्रोल्स्, तदपि नियमयति। तस्य अवयवे सति अवयवं चैतन्यं नियमयति, किन्तु अत एव मूलाविद्यावादिभिः अद्वैतिभिरुक्तम्, अद्वैत एकदेशिभिः, अद्वैत एकदेशिभिः मूलाविद्यावादिभिरुक्तं मायोपाधिकः ईश्वरः सृजति इति। अत्र श्रीचरणैरुच्यते मायोपाधिरिति कल्पितं जगद्दृष्ट्या। वस्तुतस्तु मायोपाधिर्नाम पृथक् नास्ति, ब्रह्म एकमेव कारणम्। मायोपाधिकमिति कल्पना मात्रं, तत्र सोपाधिकं सृजति इति न वक्तव्यं, ब्रह्मैव सृष्टिकर्ता। तदैव अयम् आक्षेपः युज्यते अनुपादाय किञ्चिदिति। अत्र आक्षेपः सिद्धान्तिना प्रदर्शित आक्षेपः कः, न किञ्चित् आत्मनो अतिरिक्तम् उपादाय इति भूते। तत्र उपाधिरस्ति चेत् आक्षेपस्य अवकाशः नास्ति। तत्र मायोपाधिः प्रकृत्युपाधिः अस्ति चेत् ईश्वरस्य उपाधिसहितः ईश्वरः जगत् सृजते इति वक्तुं शक्यते। तत्र अनुपपत्तिर्नास्ति। अत्र तु अनुपपत्तिं ब्रूते। अनुपपत्तिर्कदा युज्यते, यदा ईश्वर एक एव सृजति। ईश्वरः एक एव सृजति, तत्र सावयवो न भवति। तत्र ईश्वरस्य सावयत्वमुच्यते विशिष्टाद्वैतिभिः, सोपाधिकत्वमुच्यते मूलाविद्यावादिभिः। किन्तु अत्रुच्यते न सावयवः न सोपाधिकः, ब्रह्म मात्रं सृष्टिकर्ता। उपाधिः केवलं कल्पितं प्रक्रियार्थम्। उपाधिः केवलं प्रक्रियार्थं कल्पितं, वस्तुतस्तु ब्रह्म एक एव। अत्र किञ्चित् वदामि। लोके उपादानकारणं पृथक् अस्ति, निमित्तकारणं पृथक् अस्ति तक्षादिषु।
तेन दृष्टान्तबलेन अत्र अनुमानप्रमेण ईश्वरस्य सृष्टिकर्तृत्वं निश्चेतुमिच्छन्ति ते तदा अयम् आक्षेपो आयाति। अनुमानप्रमाणेन ईश्वरस्य कर्तृत्वं निश्चेतुमिच्छन्ति लोके यथा अस्ति उपादानकारणं पृथक् तत्रापि उपादानकारणं दर्शयितव्यम् ईश्वरे। यदि अनुमानप्रमाणेन निश्चेतुमिच्छति अयम् आक्षेपः आयाति, अयं विरोधः आयाति। किन्तु वयं तु केवलं शास्त्रबलादेव निश्चिनुमः ईश्वरस्य जगत्कर्तृत्वं। केवलशास्त्रबलात् क्रियते चेत् ईश्वर एव उपादानकारणम्, ईश्वर एव निमित्तकारणं, सर्वं स्वयमेव। अत्र ईश्वर एव उपादानकारणम् इत्युक्ते मूलाविद्यावादिनः उपादितया उपादानकारणम् इति मन्यन्ते। हलो, ईश्वरः उपाधिः तदा उपादानकारणम् इति। किन्तु अत्र उपाधि इत्यपि यद्यपि उपाधि इति क्वचिदुच्यते, किन्तु उपाधि इति कथनापेक्षया इतोपि स्पष्टतरपक्षः यद्यत् कारणम् अपेक्षितं तत्सर्वं परमात्मैव। तद् उपादानं वा निमित्तं वा सहकारी वा किमपि अन्यद्वा, यद्यत् कारणं तत्र कारणम् एकैकम् अवयवशः न दर्शयामः। एकैककारणं पृथक् पृथक् अवयवशः न प्रदर्शयामः। यद्यत् कारणं तत्सर्वं चैतन्यमात्रं ब्रह्मैव कारणम् एवमुच्यते। एतत् विस्तरेण श्वो वक्ष्यामि, तत् समयो जातः। श्वो वक्ष्यामि इतोपि किञ्चित् विस्तरेण, यद्यपि अधुनैव उक्तः तथापि किञ्चित् विस्तरेण श्वो वक्ष्यामि। ओम शान्तिः शान्तिः शान्तिः।